उद्देशः, लक्षणं, परीक्षा च इति। अर्थात् अस्माकं सम्प्रदाये यदा कस्यचन विषयस्य प्रतिपादनं भवति तदा आदौ उद्देशः, उद्देशो नाम नाममात्र संकीर्तनम्। अर्थात् केवलं नाम्ना तेषां तेषां विषयाणां कीर्तनम् अथवा उल्लेखः इति उद्देशो भवति। उद्देशे कृते तदनन्तरं लक्षणं कथ्यते। लक्षणं नाम असाधारण धर्मकथनम्। अर्थात् यः पदार्थः नाममात्रेण पूर्वम् उल्लिखितः तस्य पदार्थस्य कश्चन विशिष्टधर्मः, असाधारणधर्मः कथनीयः। तस्मिन्नेव पदार्थे यः धर्मो भवति तस्य धर्मस्य कथनं लक्षणं भवति। तर्हि अत्र शास्त्रे लक्षणमपि कथ्यते। तदनन्तरं तल्लक्षणं तस्मिन् पदार्थे युज्यते न वा, तत्र दोषाः भवन्ति न वा इति परीक्षा क्रियते। अनया रीत्या शास्त्रविषयः उद्देशेन, लक्षणेन, परीक्षया च प्रतिपादितो भवति। अत्र तावत् अथ योगानुशासनम् इत्युक्त्वा योगः कः इति जिज्ञासायां तस्य लक्षणं द्वितीयसूत्रेण कथयति। योगश्चित्तवृत्तिनिरोधः, योगश्चित्तवृत्तिनिरोधः, अस्य सूत्रस्य अयमर्थः। योगः चित्तवृत्तिनिरोधः। चित्तस्य वृत्तयः चित्तवृत्तयः, चित्तवृत्तीनां निरोधः चित्तवृत्तिनिरोधः इति। चित्तस्य याः वृत्तयः भवन्ति तासां वृत्तीनां निरोधः योगो भवति। अर्थात् अत्र चित्तं नाम मनः। अस्माकं सम्प्रदाये यत् मनः इति कथ्यते तदेव अत्र चित्तम् इति शब्देन व्यपदिश्यते। वस्तुतः योगदर्शने चित्तं मनः इति न अर्धान्तरम्। यतः अग्रे अग्रिमसूत्रेष्वपि एतदेव कथ्यते यत् मनसः स्थितिनिबन्धिनी इति एकत्र, चित्तवृत्तिः इति अपरत्र। अनया रीत्या वस्तुतः चित्तस्य मनसश्च अभेद एव प्रतिपादितः। अतः अस्माभिः ज्ञातव्यं यत् चित्तं नाम मनः। तर्हि चित्तवृत्तिनिरोधः इत्युक्ते मनसः वृत्तीनां निरोधः इति। तर्हि वृत्तिः नाम का? वृत्तिः नाम व्यापारः। अत्र केचन एवमपि व्याख्यानं कुर्वन्ति यत् वृत्तिः नाम यया चित्तं जीवति सा तस्य वृत्तिः, ब्राह्मणवृत्तिवत्। अर्थात् यया चित्तं जीवति, यस्याः आधारेण चित्तं जीवति, चित्तस्य जीवन आधारः का वृत्तिः इति। अतः चित्तस्य अस्तित्वमपि कया ज्ञायते? वृत्त्या ज्ञायते। अतः सर्वदा चित्तवृत्तयः भवन्त्येव। तासां चित्तवृत्तीनां निरोधः, निरोधः इत्यत्र निरुध्यते अस्मिन् इति निरोधः। निरोधः इति एका अवस्था। यदा सर्वासां वृत्तीनां लयो भवति सा अवस्था निरोधः इति। चित्तवृत्तिनिरोधः अर्थात् मनसः सर्वासां वृत्तीनां या लय अवस्था भवति तस्याः अवस्थायाः नाम योगः इति अनेन सूत्रेण प्रतिपादितं। तर्हि इदानीं पुनः अस्माकं मनसि जिज्ञासा भवति यत् योगः इति समाधिः इति च भिन्नौ शब्दौ वा इति। इदानीम् अस्मिन् विषये एवम् अस्माभिः ज्ञातव्यं यत् योगः समाधिः इति व्यासभाष्यानुसारं तयोः अभेद एव कथितः। योगः नाम समाधिरेव। सम आधा इति सम्यक् आधीयते अस्मिन् इति समाधिः। योगो नाम समाधिः। स च
सार्वभौमः चित्तस्य धर्मः। अर्थात वस्तुतः योगः सर्वासु चित्तस्य भूमिषु भवति इति। अतएव समाधिः सार्वभौमः चित्तस्य सर्वासु भूमिषु वर्तमानः इति। चित्तस्य धर्म एव सः। अतएव चित्तस्य समाधिर्भवत्येव। केवलं सः समाधिः कियत् कालपर्यन्तम् अनुवर्तते इत्यत्र भेदो भवति। इदानीं योगः समाधिः इत्युक्त्वा सः योगः चित्तवृत्तिनिरोधः इत्यपि तल्लक्षणम् उक्तम्। अतः योगः इति लक्ष्यपदं, चित्तवृत्तिनिरोधः इति तल्लक्षणं च एकेन सूत्रेण कथितं भवति। अत्र समाधिः द्विविधः। एकः संप्रज्ञातसमाधिः, अपरः असंप्रज्ञातसमाधिः इति। एतयोः द्वयोः समाधिप्रकारयोः लक्षण अग्रे उच्यते। अत्र केवलं नामोल्लेखः कृतः। अत्र संप्रज्ञातः असंप्रज्ञातः इति संप्रज्ञातः इति आदौ भवति, तदनन्तरं यदा सा अवस्था परिपक्वा भवति तर्हि असंप्रज्ञातसमाधिः इति अपरा अवस्था। एवं समाधेः प्रकारद्वयं विद्यते। अत्र चित्तवृत्तयः इति यदा उक्तं सूत्रे कथितं तर्हि चित्तस्य वृत्तयः काः इत्यपि पुनः जिज्ञासा भवति। अत्र चित्तभूमयः इति एकं वयं पश्यामः विशिष्टं शब्दं। चित्तभूमयः अर्थात चित्तस्य विभिन्नानि स्थानानि अथवा विभिन्नाः दशाः। कास्ताः? तत्र क्षिप्त, मूढ, विक्षिप्त, एकाग्र, निरुद्धाख्याः। अर्थात चित्तस्य विभिन्न दशाः भवन्ति। तत्र पञ्च समाख्याताः: क्षिप्तावस्था, मूढावस्था, विक्षिप्तावस्था, एकाग्रावस्था, निरुद्धावस्था इति। तत्र प्रायः प्राणिनां सर्वेषामपि याः दशाः भवन्ति चित्तस्य ताः क्षिप्त, मूढ, विक्षिप्तदशाः भवन्ति। तत्र रजोगुणस्य आधिक्यं भवति क्वचित्, तमोगुणस्य आधिक्यं भवति क्वचित् मनसि। तेन कारणेन तादृश स्थितिः योगस्य कृते अनुकूला न भवति। या च स्थितिः योगस्य कृते अनुकूला सा एकाग्रा स्थितिः। एकाग्रस्थित्या अग्रे यदा सः अभ्यस्यति तदा सः निरुद्धाम् अवस्थां प्राप्नोति। तस्याम् अवस्थायां सर्वाः चित्तवृत्तयः निरुद्धाः भवन्ति इति। वस्तुतः चित्तस्य सम्यक् विश्लेषणम् अत्र कृतं यत् चित्तं रजोगुणेन प्रेरितं भवति। यदा रजोगुणस्य उद्रेको भवति चित्ते तदा तत्र क्षिप्तं भवति, विक्षिप्तं भवति। तमोगुणस्य आधिक्ये तत्र मूढं भवति। एवं मनसः दशाः अत्र कथिताः सन्ति। किमर्थं? यतः एतत् चित्तं सांख्यदर्शनानुसारम् अहङ्कारात् उत्पन्नम्। अहङ्कारात् एकादश इन्द्रियाणि उत्पन्नानि। तत्र एकादशम् इन्द्रियं नाम मनः। अतः यत् यस्मादुत्पद्यते तत् तस्य गुणान् प्राप्नोति इति अस्माकं नियमानुसारं मनः यदि अहङ्कारात् उत्पद्यते तर्हि अहङ्कारस्य धर्माः मनसि आगच्छेयुः। अहङ्कारश्च बुद्धेः उत्पन्नः, बुद्धिश्च प्रकृतेः उत्पन्ना। अनया रीत्या अन्ततो गत्वा मूलकारणं सर्वेषामपि पदार्थानां प्रकृतिरिति कारणेन प्रकृतेः त्रिगुणात्मिकायाः उत्पन्नत्वात् अत्रापि मनसि त्रैगुण्यं विद्यते। अर्थात् मनसि त्रयः गुणाः भवन्ति। क्वचित् एकः गुणः अधिकः भवति, क्वचित् अपरः गुणः अधिकः भवति। अनया रीत्या मनसि गुणानामेव साम्राज्यं प्रचलति। तत्र यस्य गुणस्य यस्मिन् क्षणे आधिक्यं तदा तस्य गुणस्य प्रभावः तत्र भवति। तर्हि मनसि भवतु नाम सः गुणः अथवा तस्य गुणस्य प्रभावः। परन्तु किमर्थम् अत्र अहम् इत्यत्र तस्य आरोपः इत्यत्र सांख्यदर्शने एवं कथितं यत् प्रकृतिः जडा। अतः जडायाः प्रकृतेः
उत्पन्नानि यानि तत्त्वानि भवन्ति तानि सर्वाण्यपि जडतत्त्वानि, परन्तु पुरुषतत्त्वं तावत् चेतनतत्त्वं। चित् अथवा चितिः इति तस्य पुरुषतत्त्वस्य नामकरणं। तस्य पुरुषतत्त्वस्य चैतन्यं यदा प्रतिफलति तदा बुद्धिः अपि स्वयं चेतना इव व्यवहरति। तथैव बुद्धिवृत्तेः यदा प्रतिबिम्बनम् अत्र पुरुषे भवति तदा पुरुषः अपि बुद्धिवृत्तेः फलम् अनुभवन् इव दृश्यते। अनया रीत्या परस्परं सन्निधिर्भवति। सन्निधिर्नाम देशकालसन्निधिर्नास्ति, केवलं भोक्तृभोग्यभावः। यावत्पर्यन्तम् इदं विश्वं मम भोग्यम् इति बुद्धिः पुरुषाय कथयति तावत्पर्यन्तं पुरुषः तत्कृत दुःखानि अनुभवति। वस्तुतः अनुभवः अपि पुरुषस्य नास्ति, अनुभवः केवलं बुद्धौ भवति इति अयं विषयः अग्रे गत्वा सांख्यदर्शनेपि कथितः, अत्रापि योगदर्शने अन्तिमसूत्रेषु कथ्यमानोपि वर्तते। अतः एवं विभिन्नाः भूमयः अत्र सन्ति। तत्र चित्तम् एकस्याः भूमेः अपरां भूमिं प्राप्नोति, ततः अपरां भूमिं प्राप्नोति। अनया रीत्या सर्वदा एतासु भूमिषु विहरति चित्तमिति। तर्हि अत्र पुनः शङ्का भवेत् यत् चित्तं नाम अवयवी किं वा अनवयवी। तत्र सांख्यदर्शने योगदर्शने च चित्तम् अवयवी इति स्वीकृतम्। एकं सर्वार्थं प्रत्यर्थनियतं चित्तम् इति अग्रे कथ्यमानमस्ति। अतः एतादृशं चित्तं सर्वासु भूमिषु विहरति, तत्कृत फलानि भोगांश्च भुङ्क्ते इति अस्माभिः ज्ञातव्यम्। योगः चित्तवृत्तिनिरोधः इत्युक्ते योगो नाम चित्तस्य वृत्तीनां निरोधः। निरोधो नाम अत्र लयः इत्यर्थः। लयः कुत्र? लयः प्रायः कार्यस्य कारणे भवति, स्वकारणे लयः इति। तर्हि यथा अग्निः उत्पन्नः, अग्नेर्लयः इत्युक्ते अग्नेः किम् अभवत्? यस्मात् वायोः अग्निरुत्पन्नः सः अग्निः तस्मिन् वायौ लीयते इत्यर्थः खलु। तथैव अत्रापि चित्तवृत्तीनां लयः इत्यस्य अर्थः चित्तवृत्तयः चित्ते लीयन्ते। तर्हि चित्तं भवति, वृत्तयः न भवन्ति इत्यर्थः। तर्हि चित्तस्यापि लयो भवति वा? भवति। कदा? यदा चित्तम् अवसिताधिकारम् इति भाष्ये कथितरीत्या यदा चित्तस्य अधिकारो नश्यति तदा चित्तमपि अहङ्कारे लीयते। अहङ्कारश्च बुद्धौ लीयते। बुद्धेरपि लयः प्रकृतौ भवति, परन्तु प्रकृतिः इति अनादि अनंत तत्वम् इति कारणेन तस्याः प्रकृतेः पुनः अग्रे लयो न भवति। यतः सा प्रकृतिः केवलगुणरूपेण तिष्ठति। तत्र पुनः पुरुषस्य सम्बन्धो न भवति, संयोगो न भवति इत्यर्थः। अनया रीत्या अत्र चित्तवृत्तिनिरोधः इत्यस्य अयमर्थः यत् चित्तस्य वृत्तीनां चित्ते एव स्वकारणे एव लयः अत्र निरोध शब्देन कथितः इति अस्माभिः ज्ञातव्यम्। तर्हि चित्तवृत्तिनिरोधः योगः इत्युक्ते सः संप्रज्ञातो भवति वा असंप्रज्ञातो भवति वा? यतः पूर्वमुक्तं समाधेः योगस्य वा प्रकारद्वयमस्ति इति, संप्रज्ञातः असंप्रज्ञातः इति। तर्हि अनयोर्द्वयोर्मध्ये कस्य लक्षणमिदम् इति शङ्कायाम् एवमुच्यते, यदि अस्मिन् सूत्रे योगः सर्वचित्तवृत्तिनिरोधः इति कथ्येत सर्वशब्दग्रहणेन किं भवेत्? केवलम् असंप्रज्ञातसमाधेः लक्षणमिदं भवेत्। अतः अत्र सूत्रकारेण प्रयत्नेन सर्वशब्दः परिहृतः। तेन कारणेन अत्र उभयस्यापि ग्रहणं भवति। अर्थात् चित्तवृत्तिनिरोधः योगः इति एतद् लक्षणं संप्रज्ञातयोगस्यापि भवति असंप्रज्ञातयोगस्यापि भवति इति अस्माभिः ज्ञातव्यम्। एवं योगः चित्तवृत्तिनिरोधः इति द्वितीयं सूत्रं भवति। इतः इदानीं पुनः अस्य योगस्य फलं किम् इति जिज्ञासा भवति। यतः
फलम् अनुद्दिश्य मन्दोपि न प्रवर्तते इति खलु श्रूयते। अर्थात मूर्खः अपि यदि फलं न भवति तर्हि न प्रवर्तते, अर्थात आत्मानं तत्र न व्यापारयति इति खलु। अतः अत्रापि केनापि फलेन भाव्यं, तत् किं फलम् इत्यत्र तृतीयं सूत्रम् आरभ्यते। तदा द्रष्टुः स्वरूपे अवस्थानं, तदा द्रष्टुस्वरूपेऽवस्थानं, तदा अर्थात वृत्ति निरोध काले, चित्तवृत्तीनां निरोध काले, यदा चित्तवृत्तयः निरुद्धाः भवन्ति तस्मिन् काले द्रष्टुः पश्यति इति द्रष्टा, यः पश्यति सः द्रष्टा भवति। द्रष्टुः अर्थात तस्य किं भवति तस्य तस्मिन् काले, यदा मनसः सर्वाः वृत्तयः निरुद्धाः तर्हि तस्य द्रष्टुः किं भवति। अत्र उच्यते स्वरूपे अवस्थानं, स्वस्य रूपं स्वरूपं, स्वस्य रूपे अर्थात स्वरूपे अवस्थानं, अवस्थानं नाम अवस्थितिः विद्यमानता इत्यर्थः। तर्हि वयम् इदानीम् अनुशीलयामः। यदा मनसः सर्वे व्यापाराः सर्वाः वृत्तयः निरुद्धाः भवन्ति तदा द्रष्टा यः अंतःकरण अवच्छिन्न चैतन्य रूपेण यः जीवः भवति तस्य स्वरूपे चैतन्य रूपे एव अवस्थानं स्थितिर्भवति। अर्थात यदा जीवः योगं प्राप्नोति, मनसः सर्वाः वृत्तयः निरुणद्धि, तदा सः केवल चैतन्य रूपेण तिष्ठति। अतः तत्र अवस्थानम् इति शब्दप्रयोगः कृतः। तदा द्रष्टुः स्वरूपे अवस्थानम् इति। अत्र द्रष्टा इति प्रयोगः कृतः। द्रष्टा कः भवति, यः पश्यति। तर्हि अत्र दर्शनं कः करोति, वस्तुतः यः मनसा सह तादात्म्यं प्राप्नोति, सन्निधिं प्राप्नोति, सः द्रष्टा भवति। तस्यैव चैतन्य रूपेण अवस्थानं भवति इति। तर्हि संप्रज्ञात कालेपि एषा स्थितिः भवति वा? वस्तुतः तदा इत्यत्र संप्रज्ञात काले इत्यर्थः न स्वीकर्तव्यः, असंप्रज्ञात काले इत्येव। तर्हि असंप्रज्ञात काले सः जीवः केवल चैतन्य रूपेण भवति इति अस्माभिः ज्ञातव्यं। तदा द्रष्टुः स्वरूपे अवस्थानम् इति। अग्रे इदानीं सर्वेषां तु एषा स्थितिः न भवति, तर्हि प्रायः अस्माकं सर्वेषामपि कीदृशी स्थितिर्भवति, यत्र मनः न निरुद्धं, मनसः वृत्तयः न निरुद्धाः, तर्हि अस्माकं सर्वेषामपि का स्थितिः वदति? वृत्तिसारूप्यमितरत्र, वृत्तिसारूप्यम् इतरत्र। इतरत्र अर्थात व्युत्थान समये। योगे तावत् निरोधो भवति यदा वृत्तयः न निरुद्धाः, चित्तं प्रवर्तते, बहिर्मुखं वा अंतर्मुखं वा यदा चित्तं प्रवर्तते तस्मिन् काले, अर्थात योगानुभव भिन्न काले, तदा इतरत्र वृत्तिसारूप्यम् इति। वृत्ति सारूप्यम अर्थात वृत्तीनां सारूप्यम, सारूप्यम नाम समानरूपता, सारूप्यम भवति, समानरूपता भवति। अर्थात यादृश्यः वृत्तयः उत्पद्यन्ते तादृशीभिः वृत्तिभिः समानरूपम् इव पुरुषः प्राप्नोति। वस्तुतः पुरुषस्य रूपं तद्न भवति। किमर्थं? चितिशक्तिः अपरिणामिनी, दर्शितविषया, शुद्धा च अनंता च इति व्यासभाष्ये यत् कथितं तदनुसारं चैतन्यं नाम अपरिणामिनी इति। चितिशक्तिः अपरिणामिनी, चैतन्यम् अपरिणामी। अस्य अर्थः कः? न परिणमते इति अर्थः। अर्थात चैतन्यस्य केनापि रूपेण परिणामो न भवति, तथा अन्यत्र प्रतिसंक्रमोपि न भवति।
यस्य प्रतिसंक्रमो वा भवेत्, परिणामो वा भवेत्, तत् सर्वदा नष्टं भवति, नश्वरं भवति। अत्र तु चैतन्यं नित्यम्। अत एव गीतायामपि उक्तं प्रकृतिं पुरुषं चैव विद्धि अनादि उभावपि इति। अतः आदिरहितं यदस्ति तद् अन्तरहितमपि भवति। अतः पुरुष नाम्ना व्यपदिश्यमानम् एतत् चैतन्यं सर्वदा सर्वकालेषु भवति इति। अतः तस्य परिणामः न भवति। यः कश्चन परिणामो भवेत् सः बुद्धो भवेत्, परन्तु बुद्धि सन्निधि कारणेन पुरुषे सः परिणामः आरोप्यते। आरोपस्य कारणम् अग्रे द्वितीयपादे कथ्यमानमस्ति। तथापि एतादृशस्य सन्निधि कारणम् आरोपस्य कारणं किम् इति जिज्ञासायाम् अविद्या अज्ञानम् इति उत्तरं दत्तम्। अर्थात् अनादिकालात् प्रवर्तमानायाः अविद्यायाः अर्थात् भ्रमपरम्परायाः कारणेन पुरुषः बुद्धेः सन्निधिं प्राप्नोति। बुद्धिवृत्तीनां सन्निधि कारणेन च आत्मानं दुःखिनं मन्यते, आत्मानं सुखिनं मन्यते, आत्मानं मूढं मन्यते। अनया रीत्या यानि यानि लक्षणानि ये च धर्माः जड प्रकृतेः सन्ति तान् धर्मान् आत्मनि अविद्या कारणेन सः आरोपयति इति योगदर्शनस्य सिद्धान्तः। एवं पुरुषः वृत्तिसारूप्यं भजते, वृत्तिसारूप्यं प्राप्नोति। अर्थात् यादृशी वृत्तिः तादृशः अहम् इति भावनां प्राप्नोति। वस्तुतः तादृशी भावनापि पुरुषेण भवति, यतः पुरुषः शुद्धचैतन्यम् इत्येव। अतः भावनापि तस्य न भवति। तथापि भावनया सह तादात्म्यवशात् सः आत्मानं तादृशं मन्यमानः बहुषु जन्मसु एवं संसारचक्रम् अधिगच्छति इति। एवं सः वृत्तिसारूप्यं प्राप्य पुनः कर्मसु प्रवर्तते, गुणैः प्रचोद्यमानः इति। तत्र गुणाः पुरुषं चोदयन्ति तेषु तेषु कार्येषु। अतः सः तेषु तेषु पुनः कर्मसु प्रवर्तते। पुनः तत्कारणेन नवीनान् संस्कारान् प्राप्नोति। पुनः तैः संस्कारैः प्रचोदितः वृत्तिं प्राप्नोति, कर्म करोति। अनया रीत्या वृत्ति संस्कार चक्रम् अनिशम् आवर्तते। अर्थात् आदौ वृत्तयः भवन्ति, पुनः संस्काराः भवन्ति, संस्कारेभ्यः वृत्तयः भवन्ति, वृत्तिभ्यः पुनः संस्काराः भवन्ति इति अनया रीत्या एवम् एकं विषचक्रमिव सञ्जायते। अत्र पुरुषः यावत्पर्यन्तम् अविद्यया सहितो भवति तावत्पर्यन्तम् एतस्मिन् चक्रे प्रवर्तते इति। एवं वृत्तिसारूप्यमितरत्र इत्यनेन सूत्रेण एतत् कथितम्। इदानीं वृत्तिः यदा कथिता तर्हि एका वृत्तिर्वा बह्व्यः वृत्तयः भवन्ति वा इति शङ्का भवति। वस्तुतः अनेकाः वृत्तयः, बह्व्यः। तासाम् अनेकत्वेपि वस्तुतः इदानीं वयं शास्त्रे कति विभागान् कर्तुं शक्नुमः इति यदि विवेच्यते तदा ज्ञायते यत् अनेकाः वृत्तयः पञ्च भागेषु अथवा पञ्च विभेदेषु भवितुम् अर्हन्ति। कथम्? इदानीम् अग्रिमसूत्रेण एतदेव कथ्यते। वृत्तयः पञ्चतयः क्लिष्टाः इति। वृत्तयः पञ्चतयः क्लिष्टाः अक्लिष्टाः इति एतत् सूत्रम्। अस्य कोऽर्थः? वृत्तयः नाम चित्तस्य याः वृत्तयः निरोद्धव्याः सन्ति ताः वृत्तयः पञ्चतयः, पञ्च अवयवानि यासां ताः पञ्चतयः, पञ्च प्रकाराः इत्यर्थः। तर्हि ताः वृत्तयः मनसः पञ्चविधाः भवन्ति। क्लिष्टाः अक्लिष्टाः इति पुनः तस्य अर्थः ताः वृत्तयः पञ्चविधाः अपि क्लिष्टाः अपि भवन्ति, अक्लिष्टाः अपि भवन्ति। क्लिष्टाः नाम क्लेशसहिताः क्लेशजनयित्र्यः।
यासां वृत्तीनां कारणेन क्लेशाः भवन्ति ताः वृत्तयः क्लिष्टाः वृत्तयः। यासां च वृत्तीनां कारणेन क्लेशाः न भवन्ति ताः अक्लिष्टाः चित्तवृत्तयः। तर्हि क्लेशाः के इति पुनः जिज्ञासा भवति। योगदर्शने पञ्चक्लेशाः कथिताः। क्लेशः नाम यः आत्मानं क्लिश्नाति सः क्लेशः, यस्य कारणेन स्वयं दुःखम् अनुभवति सः क्लेशः। पञ्चते क्लेशाः के ते अविद्या, अस्मिता, राग, द्वेष, अभिनिवेशाः पञ्चक्लेशाः। अर्थात् अज्ञानम् एकः क्लेशः। यतः अज्ञानवशादेव वयं दुःखम् अनुभवामः। अज्ञानमेव सर्वस्यापि मूलं दुःखस्य। अतः अज्ञानमिति क्लेशरूपेण गण्यते। तदनन्तरम् अस्मिता। अस्मिता इति अत्र अहङ्कारः। मिथ्या अभिमानकारणेन अस्माकं सर्वेषामपि दुःखं भवति। अतः अहङ्कारः, अभिमानः, अस्मिता इति एकः क्लेशः। तेन कारणेन अग्रे गत्वा अस्माकं रागः भवति। रागः इति एकः क्लेशः। अर्थात् सुखे तत् साधने वा अस्माकं मनः पुनः पुनः प्रवर्तते। एतत् सुखं मम भवतु, एतत् सुखसाधनम् अस्ति इति पुनः पुनः तत्रैव गच्छति इति कारणेन रागः इति एकः क्लेशः। यदि सा इच्छा पूर्णा भवति तर्हि मनसः तृप्तिः, अन्यथा मनसः दुःखम्। एवं रागः इति क्लेशः। पुनः द्वेषः। द्वेषः इति दुःखे वा दुःखसाधने वा तत् परिहर्तुं या इच्छा भवति सा वस्तुतः द्वेषः इति क्लेशः। वस्तुतः यस्मात् अस्माकं दुःखं भवति तत् दुःखम् उभयमपि वयं दूरीकर्तुम् इच्छामः। तस्मात् वयं दूरे भवितुम् इच्छामः। वस्तुतः सैव इच्छा द्वेषः इति। एवं अविद्या, अस्मिता, रागः, द्वेषः इति चत्वारः क्लेशाः। इतोपि एकः क्लेशः पञ्चमः अभिनिवेशः इति। अभिनिवेशः नाम अहं सर्वदा जीवितो भवेयम्, अहं कदापि मृतः न भवेयम् इति एतादृशी इच्छा विदुषामपि भवति, पण्डितानामपि भवति। सा इच्छा अभिनिवेशः इति। एवं पञ्चभिः क्लेशैः परिक्लिश्यमानः जीवो भवति इति। तर्हि याः चित्तवृत्तयः एतान् क्लेशान् जनयन्ति ताः क्लिष्टाः। याः चित्तवृत्तयः एतान् क्लेशान् न जनयन्ति ताः अक्लिष्टाः इति। अतः सर्वदा सर्वेषां प्राणिनां क्लिष्टाः चित्तवृत्तयः भवन्ति इत्यपि नास्ति, अक्लिष्टाः अपि चित्तवृत्तयः भवन्ति। परन्तु अस्माकं जीवने वयं क्लिष्टचित्तवृत्तीनां प्रवाहं वर्धयामः इति कारणेन अस्माकं दुःखम् इति शाश्वतं भवति। यदि वयं क्लिष्टचित्तवृत्तीः परित्यज्य न्यूनीकृत्य तनूकृत्य यदि वयं अक्लिष्टचित्तवृत्तिप्रवाहं वर्धयामः तर्हि अस्माकं योगस्य कृते अधिकारो भवति। अतः अनेन सूत्रेण चित्तवृत्तिस्वरूपं स्पष्टं निगदितं यत् वृत्तयः पञ्चतयः क्लिष्टाः अक्लिष्टाः इति। तर्हि इदानीं वृत्तयः कथिताः पञ्चप्रकाराः भवन्ति इति, परन्तु ताः काः इति जिज्ञासायाम् इदानीं सूत्रं प्रवर्तते। प्रमाण विपर्यय विकल्प निद्रा स्मृतयः वृत्तयः। प्रमाण विपर्यय विकल्प निद्रा स्मृतयः वृत्तयः। ताः वृत्तयः काः इत्यत्र एतेन सूत्रेण इदानीं कथ्यते यत् पञ्चवृत्तयः नाम प्रमाणानि इति एका वृत्तिः, विपर्ययः एका वृत्तिः, विकल्पः एका वृत्तिः, निद्रा एका वृत्तिः, स्मृतिः एका वृत्तिः। एवं पञ्चवृत्तयः भवन्ति। तत्र प्रमाणानि, विपर्ययः,
विकल्पः निद्रा स्मृतिः च इति बहुपद द्वन्द्वसमाहारेण अत्र प्रमाण विपर्यय विकल्प निद्रा स्मृतयः वृत्तयः इति वाक्यं भवति। अत्र प्रमाणानि इति अस्माकं व्यवहारकारणं भवति। प्रमाणानि इति अस्माकं लोकव्यवहारकारणम्, अर्थात् वस्तुतः अस्माकं दैनन्दिनं व्यवहारं वयम् एतैः प्रमाणैरेव चालयामः। इतोपि विकल्पः विपर्ययः निद्रा इत्यपि वृत्तयः भवन्ति। विपर्ययः इति भ्रमः, विकल्पः इति वस्तु नास्ति चेदपि केवलं शब्दस्य आधारेण यदा ज्ञानं भवति तादृशं ज्ञानं विकल्पः इति। तथा निद्रा भवति, यदा तमोगुणः अधिकः भवति तदा मनसः एकं जाड्यं भवति, सा वृत्तिः निद्रा इति। तथा स्मृतिः इत्यपि एका चित्तवृत्तिः। स्मृतिर्नाम पूर्व अनुभूतस्य विषयस्य पुनः मनसि आधानम्। अनया रीत्या पञ्चवृत्तयः भवन्ति इति अनेन सूत्रेण साध्यते। इदानीम् एकैकस्यापि वृत्तिप्रकारस्य स्वरूपं कथनीयं भवति। यथा उक्तम् उद्देशः लक्षणं परीक्षा इत्यनया रीत्या एकैकस्य उद्देशः अपि नाममात्रेण संकीर्तनं करणीयं, तदनन्तरम् असाधारणधर्मः कथनीयः, तदनन्तरं सः धर्मः तत्र उपपद्यते न वा इति परीक्षा अपि करणीया। अतः इदानीं केवलम् एतासां वृत्तीनां स्पष्टविवरणं क्रियते इति। यदा प्रमाणानि इति या वृत्तिर्भवति तस्याः वृत्तेः प्रकाराः के प्रकाराः इदानीं कथ्यते। प्रत्यक्षानुमान आगमाः प्रमाणानि, प्रत्यक्षानुमानागमाः प्रमाणानि इति। प्रत्यक्षम् अनुमानम् आगमः, प्रत्यक्षञ्च अनुमानञ्च आगमश्च इति प्रत्यक्षानुमानागमाः इति द्वन्द्वः। ते प्रमाणानि इति, अर्थात् प्रत्येकं प्रमाणं भवति। प्रत्यक्षं प्रमाणम्, अनुमानं प्रमाणम्, आगमः प्रमाणम् इति योगदर्शने त्रीणि प्रमाणानि स्वीकृतानि। प्रमाणं नाम किं? प्रमाकरणं प्रमाणम् इति शास्त्रे कथितरीत्या प्रमां यत् जनयति तत् प्रमाणम्। प्रमा नाम यथार्थः अनुभवः प्रमा। यथा पदार्थो भवति तथैव यदि ज्ञानं भवेत् तस्य ज्ञानस्य प्रमा इति नामकरणम्। अत्र यदा वयं घटं पश्यामः, पटं पश्यामः, पर्वतं पश्यामः, आचार्यं पश्यामः, शृणुमः, स्पृशामः, एतादृशस्य सर्वस्यापि अनुभवस्य प्रत्यक्षम् इति खलु नामकरणं। तर्हि इदं प्रत्यक्षं प्रमाणं भवति, परन्तु प्रमाणम् इत्यपि एका वृत्तिः। अतः चित्तवृत्तिनिरोधः योगः इति कथितरीत्या अत्र अस्माभिः एते सर्वेपि जागृतावस्था व्यवहाराः निरोद्धव्याः भवन्ति। अर्थात् प्रत्यक्षम् इति अस्माभिः इन्द्रियद्वारा यत् ज्ञानं प्राप्यते तत् निरोद्धव्यम्। अर्थात् अस्माकम् इन्द्रियाणां द्वारा ज्ञानं न प्राप्तव्यं, तत्र प्रथमं तत् निरोद्धव्यम्। अतः प्रत्यक्षम् इति आदौ निर्देशः। इन्द्रियप्रणालिकया मनसः बाह्यवस्तु उपरागः इति, अर्थात् बाह्यवस्तु सम्बन्धः तदाकाराकारितम् इति। यदा मनः पदार्थ आकार आकारितं भवति तदा वयं वृत्तिः ज्ञानम् इति वदामः। प्रत्यक्षम् इति एकं प्रमाणम्, अर्थात् इन्द्रियद्वारा अस्माकं यथार्थः अनुभवः भवति। परन्तु प्रत्यक्षम् एकमात्रमेव प्रमाणं न भवति। इतोपि एकं प्रमाणम् अनुमानम्। अनु अर्थात् पश्चात्, मानं मीयते अनेनेति मानम्, अनुमानम् इति। अर्थात् सामान्य विशेष स्वरूपस्य पदार्थस्य सामान्यमात्रज्ञानं येन प्राप्यते तत् अनुमानं भवति।
प्रत्यक्षेण तावत् विशेषज्ञानम् अर्थात् सामान्य विशेषरूपस्य पदार्थस्य विशिष्टं ज्ञानं प्राप्यते। अत्र अनुमानेन सामान्यज्ञानं प्राप्यते। यथा यदा वयं पुस्तकं पश्यामः, इदं पुस्तकम् इति चक्षुषा यदा ज्ञानं भवति तत् चाक्षुषं प्रत्यक्षम्। यदा वयं पुस्तकं स्पृशामः, स्पृष्ट्वा जानीमः इदं पुस्तकमिति, तदा स्पार्शनप्रत्यक्षम्। अनया रीत्या रासनप्रत्यक्षं, श्रोत्रप्रत्यक्षम् एवं प्रत्यक्षप्रकाराः भवन्ति। परन्तु एतेन तस्य पदार्थस्य विशिष्टज्ञानं भवति। यदा वयं कुतश्चित् उपरि आगच्छन्तीं धूमरेखाम् अर्थात् धूमपङ्क्तिं दृष्ट्वा वयं वदामः तत्र अग्निरपि अस्ति इति, तदा प्रमाणं नाम अनुमानं। यतः धूमस्य ज्ञानं प्रत्यक्षं, परन्तु अग्नेः यज्ञानं प्राप्तं तद् वस्तुतः साक्षात् चक्षु